श्रीमद्भागवतं पञ्चमस्कन्धः अध षष्ठोऽध्यायः 17 श्लोकम्। यस्यामेव कवय आत्मानम् अविरतं विविधव्रजिन संसारपरितापोपदप्यमानम् अनुशवनं स्नापयन्तस्यैव परया निर्वृत्तया हि अववर्गमाद्यन्तिकं परमपुरुषार्थमपि स्वयमासादितं नो एव दृजन्ते भगवते यत्त्वेनैव परिसमाप्त सर्वार्थाः राजन् पदीर्कुरुललं भवतां यतूनां दैवं प्रियकुलपति क्व च किङ्करो भग अस्त्वेवं मङ्ग भगवान् भजतां मुकुन्दो मुक्तिं तदाधिकर्किस्वन भक्तियोगं नित्यानुभूत निजलाभनिवृत्तदृष्टक श्रेयस्तत्र चलया शिरशुब्धबुद्धेः लोकस्य यः करुणा भयमात्मलोकम् आज्ञानमो भगवते ऋषयाय तस्मै। इति श्रीमद्भागवत महापुराणे पंचमस्कन्धे ऋषभदेवानुचरिते षष्ठमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।